ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टमं दशकम् प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च। एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनिर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषान्तु सुप्तप्रबोधनसमास्ति तथापि सृष्टिः पञ्चाशदप्तमधुना स्ववयोर्धरूपम् एकं पराधमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलीये जगन्ति च त्वज्जठरं समीयुः तदेदमेकार्णवमास विश्वं तवैव वेशे फनिराजिशेषे झलैकशेषे भुवने स्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्नां चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्ति अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मत्रयान् निजान्तः स्थितेषु विश्वेषु तथा दीनाभिरन्ध्र उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेददम्भोरुहकुट्फलन्ते खलेभरातोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्त्वां कमलन्यकृन्तत् सम्पुल्लपत्रे नितरा विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्माभिधिराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपाध्वकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्धिवातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तम्।
नारायणाखिल नारायणाखिल गुरो भगवन् नमस्ते। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं नवमं दशकं जगत्सृष्टिवर्णनम्। स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदितमम्बुधा उदितमित्यनालोकयन् तदीक्षण कुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदितमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् स्म कृतनिश्चय स खलु नालरन्ध्राद्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनन्न तु कलेभरं दृष्टवान् ततः सकलनालिका विवरमार्गको मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषन्न एकाग्रधीः समाधिबलमाधदे भवदनुग्रहैकाग्रहीम् शतेन परिवत्सरै दृढसमाधिबन्धोल्लसत् प्रबोध विशदीकृत सकल पद्मिनी संभवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमुकुटोल्लसत्कटकहारकेयूरक फणिस्फुरितमेकलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभङ्गलतलोल्लसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिण वर्णित स्वगुणबं हि मा पाहि माम् लभस्व भुवनत्रयी रचन दक्षताम् अक्षताम् गृहानमदनुग्रहं कुरुदपश्च भूयो विद्धे भवत्वखिल साधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमाधद मुदित चेतसौ वेधसम् शतं कृततपास्तत सकलु दिव्य संवत्सरान् अवाप्य च तपोबलम् अतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भित पवनपाथसि पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम्।
नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूर्गमयानि तथा तिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्यागृहास्मि मतिरागविकोशभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने तदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्जमनसा सनकं सनन्दम् भूयः सनातमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः तत्पादभक्तिरसिका जगृहुर्नवानिम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूम्यध्यतो जनिमृडो भवतेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोद किल तेन सरुद्रनामाम् एकादशाव्ययतया च विभिन्नरूपम् रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रनुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घः सम्पूर्यमान भुवनत्रयभीतचेताः मामा प्रजासृजतपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा तस्यात सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराक्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ गर्दमञ्च वाणी विधाय विधितरङ्गजसङ्कुलोऽभूत् तद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगना चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य श्रीपुंसभावमभजन्मनु तत्त्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयं स्वम् गोविन्दमारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीके सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् एकादशं दशकं सनकादीना वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनम्
हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनखादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रभेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापि मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वर प्रापुरतीतकक्ष्याः भवद्दिदृक्षोन् भवनौ विविक्षोन् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाशयौ तौ हरिस्मृतिर्नोऽस्मिति नेमतुस्थान् तदेददान्याय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरासार्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्वान् उपेतमित्यातकृपन्यगादीः त्वदीयभृत्यावथ काश्यपाथौ सुरारिवीरा उदितौ दिदौ द्वौ सन्ध्या समुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः हरो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् वृषान्यरुन्धान् निजवासनान्धौ हयोर्हिरण्याक्षमहासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियां श्मां सलिले निमज्य चचार गर्वाद्विनदन् गदावान् ततो जलेशा सदृशं भवन्तं निशम्य बभ्रामगवेशयं स्वाम् भक्तैकदृश्यस्य कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहवतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवातुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्ते आहा विभो जलमहन्यपिपं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थन्त्वदङ्घ्रियुगलं शरणय्यतोऽस्य
नासापुटा समभव शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भिसदृश समजृम्भतास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरगा सकसूनुभिस्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे तासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगज्जितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणध्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवामुखघोरघोनः पूर्णप्रदीनजलदः परिघूर्णदक्ष्णा स्तोत्रन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलन्तदनुसङ्कुलनक्रचक्रम् भ्राम्यतिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेन रसातलस्तान् आकम्पयन् वसुमतीमघवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातु खानविगणय्य सुरारिकेठान् दंष्ट्राङ्कुरेण वसुधा मदधासलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्न मुस्ताङ्कुराङ्कित इवाधिकपीभरात्मा उद्धूतघोरसलिलाजलधेरुतञ्चन् क्रीडावराघवपुरेश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्ष्वधवर्णनम् हिरण्याक्षन्तावद्वरद भवदन्वेषणपरम् चरन्तं सांवर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचेनन्दन् तनुजमपि निन्दं स्तवबलम् समायावी विष्णुर्हरति भवदीया वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदका अहो आरण्योऽयं मृगहिति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तन् वितिसुतमवज्ञाय भगवन् महीन् दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसवमुद्यङ्था मृधविधौ गदापानौ दैत्ये त्वमपि हि गृहीतो न तगदः नियुद्धेन क्रीडन् घटघटकोद्घुष्टवियता तनालोकौत्सुक्यान् मिलति सुरसङ्घे धृतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे
गदोन्मर्दे तस्मिन् तव खलु गदायान्दिति भुवः गदाघाताद् भूमौ झटिति पतितायामहः भोः मृदस्मेरास्य स्वन्तनुजकुलनिर्मूलनचनम् महाचक्रं श्रुत्वा करभुवि ददानोरुरुचिषे ततः शूलङ्कालप्रतिमरुषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलु विदतं स्वां समतनोत् गलन्माये माया स्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपातेन विधुते तथो माया चक्रे विदतघनरोषान्दमनसम् गरिष्ठाभिर्मुष्टे प्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपादप्रमथितः गलद्रक्तो वक्त्रादपददृशिभिः श्लाघितहतिः तदा त्वामुद्धाम प्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्ध्राभिस्तुतिभिरनुवन्नध्वरतनुम् क्वचिच्छन्दो रोमस्वपि कुशगणचक्षुषि घृतम् चतुर्होतारोऽघ्रौ सृगपि वदने चोदरगिडा गृहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदकलदेशुपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्यामूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्टं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्ष्वधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानं समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनम् चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः दृगिनच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्भम् विलसत्केलि सरोजपाणिपद्मम् हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्वकर्दमाय सुवते पुलकावृताय तस्मै मनुपुत्रीन्दयितां न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरिति नारदोपदिष्टः समगात्कर्दममागधि प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादं सपनुस्वदुपासनप्रभाभा दयिता कामकृते कृते विमाने पणिताकुलसङ्कुलो नवात्मा
व्यहरद्देवपथेषु देवहूत्या शतवर्षमतौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वजननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायाम तदेव देवहूत्याम् कपिलस्वमजायथा जनानां प्रतयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्मुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं पञ्चदशं दशकं कपिलोपदेशः मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृतपरुन्धे भक्तियोगस्तु शक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरुदित्वं देवहूत्यै नगादीः प्रकृतिमहदहङ्काराशमात्राश्च भूतान् यपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिदित्वं देवहूत्यै नगादीः प्रकृतिगतगुणौघैर्नाज्यते पुरुषोऽयम् यति तु सजति तस्यान् तद्गुणास्तं भजेरन् पदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिदित्वं देवहूत्यै नगादीः विमलमतिरुपातैरासनाद्यै मदङ्गम् गरुडसमधिरूढं दिव्यभूषायुधाङ्गम् रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिदित्वं देवहूत्यै नगादीः मम गुणगणलीला कर्णनैकीर्तनाद्यैः मयि सुरसरिदोघः प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा मृत्योर्विजेत्री कपिलतनुरिदित्वं देवहूत्यै नगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बम् प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनामय्यभक्तः कपिलतनुरिदित्वं देवहूत्यै नगादीः युवति जठर किन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बतमुह्यत्येव तारुण्यकाले कपिलतनुरिदित्वं देवहूत्यै नगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्वोपगामी मयि निहितमकामं कर्म तु तत्पथार्थं कपिलतनुरिदित्वं देवहूत्यै नगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वङ्गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्याम् परम किमु बहुत्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं
वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपादत् स्वभक्तिम् इति श्रीमन्नारायणीके कपिलोपदेशं नाम पञ्चदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।